राम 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 सर्वेषां स्वागतम्। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। राम राम राम. Welcome to all of you. This is our 12th class of Vishnu Sahasranam, chanting the Vishnu Sahasranama Stotram. My sincere salutations to all the Jeshtaha, elderly scholars who are in this journey of our Vishnu Sahasranama Stotram chanting. And thank you for all of you for making time to join the class today. I have one change and one request to make to all of you. In the interest of time, so that we learn new shlokas more, I am making slight change in the way we were chanting the shlokas all these classes. We were last few classes we were chanting all the um, dhyana shlokas and then learning the new shlokas. So from today onwards, like I announced in the last class, we will chant only the few dhyana shlokas and then start the Vishnu Sahasranama directly. That's a change that we're making. The request is it will take about 10 minutes. So from next class onwards, if you can, so the class starts at 7:30 Indian Standard Time. If you can start at 10 minutes before and chant by yourself all the dhyana shlokas. So you chant all the dhyana shlokas by yourself, and then so by 7:30 you are ready. By the time we start the class, you are ready for starting from the Sahasranama. That is the request that I have. So what you can also do is in the last, I guess in the ninth class, I guess ninth or 10th, I have chanted the entire dhyana shlokas. So even if you're not very comfortable, you can put that on from the class, from the homepage. You can chant along with it, and then you 7:30 be ready for the chanting the Vishnu Sahasranama. That's the request I have. So from next week, to take 10 more minutes to chant the dhyana shlokas before you join the class. Dhanyavadaha. With that, we will start with the condensed version of the uh, dhyana shlokas. Urmi, Yes, sir. yes, you can start. I can't see the screen. Oh, क्षम्यताम्.
You can see the screen now. Yes. Okay, ahead. Om शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातन्तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लिप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनैर्योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये धन्यवादः उर्मी. इशु. विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः
भूतकृद्भूतकृद्भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रदर्दनः प्रभूतस्तृतकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भः माधवो मधुसूदनः धन्यवादः इषु अमोघ ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरोऽप्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सत्पादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविदप्यङ्गः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गः धृतात्मा नियमो यमः वेद्यो वैद्यः अमोघः धन्यवादः तत् न पाठितं we will learn that in today's class. Rashmi, वेद्यो वैद्यः सदा योगी वेद्यो वैद्यः सदा योगी वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वीरः माधवो मधुः वीरः माधवो मधुः अतीन्द्रियो महामायः अतीन्द्रियो महामायः
अतीन्द्रियो महामायः महोत्साहो महाबलः महोत्साहो महाबलः महोत्साहो महाबलः things to note here. Vedyo Vaidyah Sada Yogi, therefore it becomes Vedyo Vaidyas Sada Yogi. The additional Sakara, half Sakara comes there. Vedyo Vaidyas Sada Yogi. Then Madhavaha Mahaprana there. Madhuhu is also Mahaprana there. Note these things while chanting. Vedyo Vaidyas Sada Yogi Viraha Madhavo Madhuhu. वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः. Rashmi, there I don't hear the stress on the sakara there. Vaidyas Sada Yogi. Vedyo Vaidyas Sada Yogi Viraha Madhavo Madhuhu. वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः. अतीन्द्रियो महामायः महोत्साहो महाबलः. अतीन्द्रियो महामायः महोत्साहो महाबलः अतीन्द्रियो महामायः महोत्साहो महाबलः. Uttamam. Now the full shloka. Vedyo Vaidyas Sada Yogi Viraha Madhavo Madhuhu Atindriyo Mahamayah Mahotsaho Mahabalaha. वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः. Uttamam. Issue. महाबुद्धिर्महावीर्यः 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 महाशक्तिर्महाद्युतिः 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 अनिर्देश्यवपुः श्रीमान् अनिर्देश्यवपुः श्रीमान् अनिर्देश्यवपुः श्रीमान् अमेयात्मा महादृधृक् अमेयात्मा महादृधृक् अमेयात्मा महादृधृक्. Things to note. Mahabuddhihi, dha is Mahaprana there. So Mahabuddhihi, Mahaviryah, therefore it is Mahabuddhir Mahaviryah. So the Rakara should be heard there. Mahabuddhir Mahaviryah. Similarly, Mahashaktihi, Mahadyutihi, Mahashaktir Mahadyutihi. Rakara should be heard there. Mahashaktir Mahadyutihi there. Then in the second line, Anirdeshya Vapuhu Shriman Vapush Shriman. Anirdeshya Vapush Shriman. Ameyatma Mahadri Dhrik. So we should be very careful to pronounce all the three letters there. The, Rakara and Dhr. Mahaprana Dhr. Mahadri Dhrik. Okay.
Now we'll chant the full line. Mahabudhirmahaviryah Mahashaktirmahadyutihi. महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक्. अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक्. महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृक्. अमोघ. महेश्वासो महीभर्ता महेश्वासो महीभर्ता महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः. श्रीनिवासः सताङ्गतिः श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः अनिरुद्धः सुरानन्दः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः. Things to note. Mahi Bharta, Maheshwaso Mahi Bharta. Bha is Mahaprana there. Srinivasah Satam, Srinivasas Satam. Satam Gatihi, it becomes Satang Gatihi. That's how we pronounce Satang Gatihi. Then in the second line, Aniruddha Mahaprana there. Otherwise, it should be okay. So now we'll chant the full line. Maheshwaso Mahi Bharta. श्रीनिवासः सताङ्गतिः. महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः. अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः. अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः. महेश्वासो महीभर्ता श्रीनिवासः
सतां गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदां पतिः। Rashmi. मरीचिर्दमनोहंसः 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 सुपर्णो भुजगोत्तमः सुपर्णो भुजगोत्तमः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः हिरण्यनाभः सुतपाः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः पद्मनाभः प्रजापतिः पद्मनाभः प्रजापतिः Let us to note Bhujagottamaha, Bha is Mahaprana there. Again in the second line, Hiranyanabha, Bha is Mahaprana. Then Visarga is followed by Sakara. So Hiranyanabha Sutapaha, Padmanabha, Bha is Mahaprana. Then again Visarga is followed by Pa, Pakara. Therefore Padmanabha Prajapatihi. Those are the things to note in this shloka. मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः उत्तमम् इषु अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः किञ्चित् पिच् इषु अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः उपरि उपरि स्वल्प मेले अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः सन्धाता सन्धिमान् स्थिरः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता अजो दुर्मर्षणः शास्ता अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः विश्रुतात्मा सुरारिः विश्रुतात्मा सुरारिः क्षम्यतां विश्रुतात्मा सुरारिः
विश्रुतात्मा सुरारिः विश्रुतात्मा सुरारिः Things to note in the shloka: Amrutyuhu Sarvadrik, Amrutyus Sarvadrik. Then Sandhata Dha is Mahaprana there. Sandhiman Dha again Mahaprana. Sthiraha is there. Tha is Mahaprana there. Ajo Durmashanaha Shasta Durmashana Shasta there. Things, note these things while chanting the shloka. Amrutyus Sarvadriksimha Sandhata Sandhiman Sthiraha. अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः. अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः. अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः उत्तमम्. रश्मि. गुरुर्गुरुतमो धाम गुरुर्गुरुतमो धाम गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः सत्यः सत्यपराक्रमः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी निमिषो निमिषस्रग्वी निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः वाचस्पतिरुदारधीः वाचस्पतिरुदारधीः. Things to note again in the shloka: Gurur Gurutamo Dhama. Dha is Mahaprana there. Some people say Dhamaha. It is not. Gurur Gurutamo Dhama. Satyah Satyaparakramaha. Satyas Satyaparakramaha. There additional sakara. One thing which I have not highlighted here is Nimisho Nimishaha Sargvi. Visarga is followed by sakara. Nimisho Nimishas Sargvi. Vachaspatirudara Dhihi. Dha is Mahaprana there. Note these things while chanting the shloka. Gurur Gurutamo Dhama Satyas Satyaparakramaha. गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी
वाचस्पतिरुदारधीः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः. उत्तमम्. इषु अग्रणीर्ग्रामणी श्रीमान् अग्रणीर्ग्रामणी श्रीमान् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः न्यायो नेता समीरणः न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रमूर्धा विश्वात्मा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात्. Things to note: Agranir Gramanihi Shriman, Gramani Shriman. Then Sahasramurdha, Dha is Mahaprana there. Sahasraksha, Sahasrapat, Sahasraksha, Sahasrapat. That's how it comes. We will chant the full line now. Agranir Gramani Shriman, Nyayo Neta Samiranaha. अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्. अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्. उत्तमम्. रश्मि आवर्तनो निवृत्तात्मा आवर्तनो निवृत्तात्मा आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवृतः सम्प्रमर्दनः संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अहः संवर्तको वह्निः अहः संवर्तको वह्निः अनिलो धरणीधरः अनिलो धरणीधरः अनिलो धरणीधरः. Many letters to give importance to in this shloka. Avartano nivrittatma. Nivrittatma, there is takara and additional takara. Nivrittatma is there, so you should pronounce that clearly. Samvritaha, samvritaha.
note there. Then samvritaha is visarga is followed by sakara again. Samvrita sampramardanaha. In the second line, ahaha samvartakah, ahas samvartakah. Again here again one more. Sam the anuswara is followed by va samvartakah. It is vanhihi anilo dharani dharaha. Dha is mahaprana. Again dharani dharaha is mahaprana. Note all these things while chanting this shloka. We'll chant the full line now. आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः. आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः. आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः. अहः संवर्तको वह्निः अनिलो धरणीधरः. अहः संवर्तको वह्निः अनिलो धरणीधरः. अहः संवर्तको वह्निः अनिलो धरणीधरः. आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः. अहः संवर्तको वह्निः अनिलो धरणीधरः. आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः. अहः संवर्तको वह्निः अनिलो धरणीधरः. आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः. अहः संवर्तको वह्निः अनिलो धरणीधरः. इषु सुप्रसादः प्रसन्नात्मा सुप्रसादः प्रसन्नात्मा सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः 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 सत्कर्ता सत्कृतः साधुः सत्कर्ता सत्कृतः साधुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः जह्नुर्नारायणो नरः जह्नुर्नारायणो नरः things to note. Suprasadah prasannatma suprasadah prasannatma. Vishwadhrik dha is mahaprana. Vishwabhuk bha is mahaprana. Vibhuhu bha is mahaprana again. So there are three. Note all the things, all the three letters. Then in the second line, satkarta satkritah sadhu satkritah sadhu dha sadhu dha is mahaprana there. Note all these things while chanting. सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः. Issue yourself muted. सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः. सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः सुप्रसादः
प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः. सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः. सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः. रश्मि असंख्येयो प्रमेयात्मा असंख्येयो प्रमेयात्मा असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः. there is no mahaprana in vishishtah. It is vishishtah. विशिष्टशिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः. सिद्धार्थः सिद्धसंकल्पः सिद्धार्थः सिद्धसंकल्पः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः सिद्धिदः सिद्धिसाधनः सिद्धिदः सिद्धिसाधनः. things to note. Asankhyeyo, kha is mahaprana there. Asankhyeyo prameyatma vishishtah shishtakruchuchihi, which is cha is mahaprana there. Shishtakruchuchihi. Then again siddharthah, dha is mahaprana, tha is mahaprana. Siddharthah. The one I have not highlighted here. Siddharthah siddhi sankalpah. Siddhartha siddhi siddha sankalpah. There you need to know again siddha sankalpah, dha is mahaprana there. Again here siddhidah, dha is mahaprana, siddhi dha mahaprana, sadhanah mahaprana, full of mahaprana in this shloka. Please note all these while chanting. असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः
सिद्धिदः सिद्धिसाधनः उत्तमम् अमोघ आम्। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमां स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः
सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः Uttamam. So I guess today we were able to cover 10 shlokas. I know we took little more time. Now you can raise your hands whoever wants to practice the shlokas that we learned today. You can start raising your hands. I will try to call out one by one. This is from shloka here. Deepa Sarat. Ram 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 sir. Ram Ram. Vedyo Vaidyaha. वेद्यो वैद्यः सदा योगी वेदः माधवो मधुः अतीन्द्रियो महामायः महोत्साहो महाबलः Uttamam. धन्यवाद सर Gomati Sarangan. It shows offline. I'm not sure if you are there. Gomati Sarangan, you are self-muted. Okay, not there, looks like. Pramod KM. Pramod Mahabuddhir Mahaviryah. राम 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 स्वामी Ram Ram Ram. Mahabuddhir Mahaviryah. आम् महाबुद्धिर्महावीर्यः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृदृक् Uttamam. There's one small thing to note. Anirdeshya Vapuhu Shriman, which is right. So when we join and say Vapuh Shriman, it becomes Anirdeshya Vapuh Shriman. Otherwise, it was perfectly okay. Thank you. Dhanyavadaha. Vijay Sankar. धन्यवादः महोदय Vijay Sankar. You are self-muted, I guess. Vijay Shankar. Okay, I guess they can't hear. Mahalakshmi Balaji. महेश नमस्ते महेश्वासो महीता श्रीनिवास सतातिः अनिरुद्धसुरानन्दः गोविन्दो गोविदान्पतिः Uttamam, good try, which was very, everything was good. The only thing is, I heard it as Govidan Patihi. It is not Govidam, Govidam. Govindo Govidam Patihi. Otherwise, it was perfectly गोविन्द okay. गोविन्द Govidam Patihi. Okay, correct. Dhanyavadaha. Mahalakshmi Balaji. Yeah. नमस्ते Marichirdama. महोदय Namaste. मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः Uttamam. Good try. Bhavya Venkatesh. Amrityus Sarvadrik. Bhavya Venkatesh. I guess you are self-muted.
Looks like not there. Okay, Gopika. नमस्कारः Namaskaraha. Amrityus Sarvadrik. अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विश्रुदात्मा सुरारिः Uttamam. Shyamala Rajagopalan. Gurur Gurutamo. राम राम Ram Ram Ram. गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्वग्वी वाचस्पतिरुदारधीः Can you tell the second line again? Nimisho Nimishaha. निमिषो निमिषस्वग्वी It is वाचस्पतिरुदारधीः small correction. It is Sragvi. Sa with Rakara. Sragvi. स्रग्वी Sragvi. Ha. Nimisho Nimisha Sragvi. Otherwise, all the निमिषो other. निमिषस्वग्वी वाचस्पतिरुदारधीः Other things are perfect. Thank you. Dhanyavadaha. Sudha K. Yeah. धन्यवाद Sudha K. I guess you are self-muted. Sudha K looks like not able to hear. Sudha K. अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् Uttamam. Uttamam. Very good. Chitra Tyagarajan. Oh, I guess. 1 second. Chitra Tyagarajan. Avartano. Namaste. Yeah. Namaste. Namaste. Avartano Nivrittatma. आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः Uttamam. Very good. Excellent. Vipin. Vipin V. Yes, sir. Suprasadha. Ram Ram. सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः. Pronunciation was all good. Only thing is, if you can stress little more on the Mahapranas, it will be good. Vishwadhrig, Vishwabhug, Vibhuhu, again Sadhuhu in everywhere. If you can stress little more on the Mahapranas, it will be good. Dhanyavadaha. Meena Raman. All others, please mute yourself. I can hear some other voice also. Meena Raman, I guess you are self-muted. Meena Raman looks like not there. Okay. Mahesh Kumar VK. Asankheyo. असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृतिः सिद्धार्थसिद्धसंकल्पः सिद्धिदसिद्धसाधनः. You have to practice little more. Asankheyo prameyatma vishishtaha. Till there it was correct. Shishta kritchuchihi. Kritchuchihi. That was little, you might have to pronounce on the Mahaprana. Chuchihi. Siddhartha. Mahaprana again. Give little more stress on the Mahapranas. Otherwise it was good. Thank you. Krishna Narayanan. Same shloka. Asankheyo. Namaskaram. असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसंकल्पः सिद्धिदसिद्धिसाधनः. Uttamam. Devi Bhavani. Thank you.
Asankheyo Prameya. Same shloka. Devi Bhavani. Okay, ma'am. असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धदसिद्धसाधनः Uttama. Very good. Thank you. We're already 5 minutes after the class. So we will end here. Maybe what we'll do is we have completed 27 shlokas. Maybe after the next class, we will have one practice session of all the, maybe by the time we would have completed 37 or 40 shlokas. After that, we will have one practice session for all. All of you will be able to practice once again. Thank you. One question which is coming repeatedly is, now we have done 12 classes. Can we request others? There are other people who wants to join the class. Can they join? Yes, they can definitely join. Please spread the word. Other people can join even now. The only thing is um, if they can watch the videos that are there already of all the last 10 classes, it will be good, and then it will be easy for them to continue from here. That will be good. As requested, I remind once again that from next class onwards, please complete the dhyana shlokas, parayanam of dhyana shlokas before joining the class, and then so that we can start with the dhyana with the sahasranama directly. Dhanyavadah. Please continue your prayer for the Vishwakshema. Please keep chanting Vishnu Sahasranama every day, or keep listening to Vishnu Sahasranama every day. That will bring lot of solutions, easy solutions for the entire world. Lokaha samastaha sukhino bhavantu. Dhanyavadah. Ram Ram Ram.